पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि ज्ञानवैभवं वेदवाङ्मयं लसति यत्र भवभयापहारि मुनिभिरार्जितं कीर्तिरार्जिता यस्य प्रणयनात् व्यासभासकालिदास बाणमुख्यकविभिः स्थानमूर्जितं यस्य मन्वते वाग्विचिन्तका हि वाक्षु यस्य वीक्ष्य मधुरताम् यद्विना जना नैव जानते भारतीय संस्कृतिं सनातनाभिधाम्बरां जयतु संस्कृतं संस्कृतिस्तथा संस्कृतस्य संस्कृतेश्च प्रणयनाच्च मनुकुलम् जयतु संस्कृतं जयतु मनुकुलं जयतु जयतु संस्कृतं जयतु जयतु मनुकुलं जयतु जयतु संस्कृतं जयतु जयतु मनुकुलम्। नमस्ते। हरे कृष्ण। हरे कृष्णा। हरे कृष्णा। हरे कृष्ण। पठति बालकः पठति बालिका पठति लिखति बालकः लिखति बालिका लिखति वदति बालकः वदति बालिका वदति पाठयति बालकः पाठयति बालिका पाठयति क्रीडति क्रीडति बालिका क्रीडति। उत्तमं बालकः क्रीडति बालिका क्रीडति गायति बालकः गायति बालिका गायति नृत्यति बालकः नृत्यति बालिका नृत्यति नमति बालिका नमति पश्यति बालकः पश्यति बालिका पश्यति बालकः पश्यति बालिका पश्यति खादति बालकः खादति बालिका खादति पिबति बालकः पिबति पिबति बालिका पिबति गच्छति बालकः गच्छति बालिका गच्छति आगच्छति बालकः आगच्छति बालिका आगच्छति धावति बालकः धावति बालिका धावति पृच्छति बालकः पृच्छति बालिका पृच्छति क्रीडति बालकः क्रीडति बालिका क्रीडति पठति बालकः पठति बालिका पठति वदति बालकः वदति बालिका वदति शृणोति बालकः शृणोति बालिका शृणोति उपविशति बालकः उपविशति बालिका उपविशति उत्तिष्ठति बालकः उत्तिष्ठति बालिका उत्तिष्ठति नमति बालकः नमति वदति बालकः वदति बालिका वदति सम्यक्। अपूर्वा भगिनी पठति
बालकः पठति बालिका पठति नमति बालकः नमति बालिका नमति गच्छति बालकः गच्छति बालिका गच्छति आगच्छति बालकः आगच्छति बालिका आगच्छति स्ववाक्यं जनकः गच्छति जननी गच्छति सहोदरः पठति सहोदरी पठति धन्यवादाः भक्ति भगिनी वदति बालकः वदति बालिका वदति पाठयति बालकः पाठयति बालिका पाठयति चालयति बालकः चालति बालिका चालयति कथयति बालकः कथयति बालिका कथयति सम्यक् स्ववाक्यं अध्यापिका पठति छात्रा शृणोति उत्तमं। गगन पठति बालकः पठति बालिका पठति नमति बालकः नमति बालिका नमति पश्यति जनकः पश्यति जननी पश्यति गच्छति अध्यापिकः गच्छति अध्यापिका गच्छति अध्यापकः गच्छति अध्यापिका गच्छति सम्यक् स्ववाक्यं छात्रः लिखति छात्री लिखति छात्रः छात्रा छात्रा लिखति गायकः गायति गायिका गायति सम्यक् उत्तमं शर्मिला भगिनी पृच्छति जनकः पृच्छति जननी पृच्छति शृणोति गायकः शृणोति गायिका शृणोति नृत्यति नर्तकः नृत्यति नर्तकी नृत्यति स्ववाक्यं अध्यापकः पाठयति अध्यापिका पाठयति बालकः खादति बालिका खादति दानिका भगिनी नमति बालकः नमति बालिका नमति वदति जनकः वदति जननी वदति खादति बालकः खादति बालिका खादति पिबति बालकः पिबति बालिका पिबति उत्तमं स्ववाक्यं बालकः पठति बालिका पठति अध्यापकः पाठयति छात्रः पठति उत्तमं धन्यवादाः पूनम भगिनी पठति बालकः पठति अध्यापकः पाठयति बालकः पठति बालिका पठति एकं क्रियापदं लिखति बालकः लिखति बालिका लिखति खादति बालकः खादति बालिका खादति पिबति बालकः पिबति बालिका पिबति सम्यक् स्ववाक्यं जनकः खादति जननी खादति पितामहः पिबति मातामहः पिबति पितामहः पितामही मातामहः मातामही सम्यक् उत्तमं धन्यवादाः भगिनी लवीना भगिनी
गच्छति कः गच्छति बालिका गच्छति आगच्छति बालकः आगच्छति बालिका आगच्छति उपविशति बालकः उपविशति बालिका उपविशति उत्तिष्ठति बालकः उत्त- उत्तिष्ठति बालिका उत्तिष्ठति उत्तमं स्ववाक्यं भगिनि अध्यापकः पाठयति अध्यापिका पाठयति हम्म बालका अ, शृणोति बालिका शृणोति उत्तमं भगिनि धन्यवादः गायकः गायति गायिका गायति उत्तमम् आशीष महोदय धावति बालकः धावति बालिका धावति नमति बालकः नमति बालिका नमति मिलति बालकः मिलति बालिका मिलति सम्यक् स्ववाक्यं अध्यापिका पठति अध्यापक पठति अध्यापकः पठति पठति इतोपि अध्यापिका अध्यापकः श्रोतीति बालकः पठति किं करोति अध्यापकः अध्यापका पठति बालकः श्रोतति शृणोति वा शृणोति शृणोति सम्यक् शृणोति शृणोति अन्य सर्वे हैंड रेज करोति वा हस्तम् उन्नयतु कृपया नमन् वदतु पठति बालकः पठति बालिका पठति गच्छति जनकः गच्छति जननी गच्छति सम्यक् स्ववाक्यं अध्यापिका पाठयति बालकः शृणोति अध्यापकः पाठयति अध्यापिका पाठयति कपिल महोदय धावति बालकः धावति बालिका धावति क्रीडति बालकः क्रीडति बालिका क्रीडति सम्यक् स्ववाक्यं नर्तकः नृत्यति नर्तिका नृत्यति गायकः गायति गायिका गायति उत्तमं सम्यक् धन्यवादाः रुचिता भगिनी नमति बालकः नमति बालिका नमति लिखति बालकः लिखति बालिका लिखति पठति बालकः पठति बालिका पठति सम्यक् स्ववाक्यं छात्र गच्छामि छात्रा गच्छामि छात्रः गच्छति छात्रा गच्छति गच्छति बालकः अगच्छति बालिका अगच्छति बालकः आगच्छति बालिका आगच्छति आगच्छति सम्यक् उत्तमं स्वाति भगिनी स्ववाक्यं छात्रः पश्यति छात्राः पश्यति छात्रः छात्रा छात्राः पश्यति छात्रा पश्यति जनकः खादति जननी खादति अध्यापकः पाठयति अध्यापिका पाठयति सम्यक् उत्तमम् अन्य कोऽपि वदति वा सद्या वदतु वाक्यं वदतु जनकः गच्छति जननी आगच्छति नर्तकः पठति नर्तकी पठति छात्रः लिखति छात्रा लिखति सम्यक् उत्तमं धन्यवादाः धृति वदति वा नर्तकः नृत्यति नर्तकी नृत्यति सहोदरः धावति सहोदरी धावति
बालकः तरति बालिका तरति। सम्यक् उत्तमं। पूनं भगिनी। पूनं भगिनी अस्ति वा? प्रेमानन्द महोदय। जी यस। आम् पूनं भगिनी वदतु। जनकः आगच्छति, जननी आगच्छति, सहोदरः पिबति, सहोदरी पिबति। सम्यक्। प्रेमानन्द महोदय। बालकः क्रीडति, बालिका क्रीडति, बालकः पिबति, बालिका पिबति, बालकः धावति, बालिका धावति, बालकः गायति, बालिका गायति, अध्यापकः पठयति, अध्यापिका पठयति। पाठयति। सम्यक् उत्तमं धन्यवादाः। अश्विनी भगिनी। वाक्यम्। बालकः धावति, बालिका धावति, छात्रः पठति, छात्रा पठति, जनकः पिबति, जननी पिबति, गायकः गायति, गायिका गायति। धन्यवादाः। अन्य कोऽपि? देवाचार्य। पुत्री पिबति, पुत्र पिबति, पुत्रः पिबति, पुत्री पिबति। सम्यक्। पुरुषः आगच्छति, महिला आगच्छति, सम्यक्। युवकः क्रीडति, युवकी क्रीडति, युवकः युवती। सम्यक्। ज्येष्ठः पठति, ज्येष्ठा पठति, अनुजा क्रीडति, अनुजा क्रीडति, सम्यक्। जनकः खादति, जननी खादति, पितामहः उपविशति, पितामही उपविशति। सम्यक् उत्तमं धन्यवादाः। अन्य संसीराज भगिनी, संदेश महोदय। हाँ कृपया वदतु, अभ्यासं करोतु। बालिका पिबति, बालक पिबति, बालकः पिबति। सम्यक्। पर्याप्तं वा? अस्तु। छात्रा लेखति, छात्र लेखति, छात्रः छात्रा। सम्यक् स्पष्टम्। अग्रे। बालकः पठति, बालकः पठति वा? आम् बालकः पठति। न बालकः न पठति। बालकः लिखति, बालकः लिखति वा? आम् बालकः लिखति। न बालकः न लिखति। बालकः खादति, बालकः खादति वा? आम् बालक खादति। बालक न खादति। न बालकः न खादति। पिबति, बालकः पिबति वा? बालकः पिबति वा? बालक पिबति, न बालक पिबति। न पिबति। बालकः गच्छति, बालकः गच्छति वा? आम् बालक गच्छति, न बालक न गच्छति। सम्यक्। शर्मिला भगिनी, बालकः आगच्छति, बालकः आगच्छति वा? आम् बालकः आगच्छति। न बालकः न आगच्छति। सम्यक्। आशीष महोदय, बालकः नमति, बालकः नमन वा? आम् बालकः नमन नमति, नमति, न बालकः न नमति। सम्यक्। रुचिता भगिनी, बालकः पठति, बालकः पठति वा? आम् बालकः पठति। न बालकः न पठति। उत्तमम्। अपूर्वा भगिनी, बालकः पश्यति, बालकः पश्यति वा? आम् बालकः पश्यति। न बालकः न पश्यति।
लवीना भगिनी बालकः लिखति। बालका लिखति वा? आं बालका लिखति। न बालका न लिखति। दानिका भगिनी बालकः वदति। बालकः वदति वा? आं बालकः वदति। न बालकः न वदति। स्वाति भगिनी बालकः उपविशति। बालकः उपविशति वा? आं बालकः उपविशति। न बालकः न उपविशति। सम्यक्। अन्य कोऽपि वदति वा? गगन बालकः नृत्यति। बालकः नृत्यति वा? आम् बालकः नृत्यति। न बालकः न नृत्यति। भक्ति भगिनी बालकः क्रीडति। बालकः क्रीडति वा? आं बालकः क्रीडति। न बालकः न क्रीडति। धृति बालकः गच्छति। बालकः गच्छति वा? आं बालकः गच्छति। न बालकः न गच्छति। समं। सद्या बालकः पठति। बालकः पठति वा? आं बालकः न पठति। न बालकः न पठति। पूनम भगिनी बालकः वदति। बालकः वदति वा? आं बालकः वदति। न बालकः न वदति। उत्तमं। धन्यवादः। चषकः अस्ति। चषकः अत्र अस्ति। चषकः अत्र अस्ति। पुस्तकम् अस्ति। पुस्तकम् अत्र अस्ति। पुस्तकम् अत्र अस्ति। धनस्यूतः अस्ति। धनस्यूतः अत्र अस्ति। अत्र स्थालिका अस्ति। स्थालिका अत्र अस्ति। स्थालिका अत्र अस्ति। घटी अस्ति। घटी अस्ति। घटी अत्र अस्ति। अत्र अस्ति। अत्र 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 सम्यक्। अत्र चषकः चषकः अत्र अस्ति। चषकः अत्र अस्ति। कंसः कंसः अत्र अस्ति। पुस्तकम् पुस्तकम् अत्र अस्ति। उपनेत्रम् उपनेत्रम् अत्र अस्ति। उपनेत्रम् अत्र अस्ति। दूरवाणी दूरवाणी अत्र अस्ति। कूपी कूपी अत्र अस्ति। सम्यक्। अत्र अत्र चषकः अत्र अस्ति। एकनिमिषम्। चषकः अत्र अस्ति। आसन्दः तत्र अस्ति। आसन्दः तत्र अस्ति। तत्र अत्र तत्र स्थालिका अत्र अस्ति। जवनिका तत्र अस्ति। तत्र अभ्यासपुस्तकम् अत्र अस्ति। रामायणं तत्र अस्ति। तत्र सम्यक्। पाञ्चालिका तत्र अस्ति। पाञ्चालिका तत्र अस्ति। कपाटिका तत्र अस्ति। तत्र चषकः चषकः तत्र अस्ति। कंसः तत्र अस्ति। स्थालिका तत्र अस्ति। पुत्रः
पुत्रः पुत्रः तत्र अस्ति बालकः बालकः तत्र अस्ति जनकः जनकः स्पष्ट अत्र अत्र तत्र सम्यक् अत्र तत्र आसन्दः तत्र अस्ति आसन्दः कुत्र अस्ति जवनिका तत्र अस्ति जवनिका कुत्र अस्ति रामायणं तत्र अस्ति रामायणं तत्र अस्ति रामायणं कुत्र अस्ति पाञ्चालिका तत्र अस्ति पाञ्चालिका तत्र अस्ति कपाटिका तत्र अस्ति सम्यक् उत्तमम् बालकः तत्र अस्ति बालकः कुत्र अस्ति तत्र अस्ति चषकः तत्र अस्ति चषकः कुत्र अस्ति चषकः तत्र अस्ति उत्तमम् पुस्तकं तत्र अस्ति पुस्तकं कुत्र अस्ति पुस्तकं तत्र अस्ति अत्र वृक्षः अस्ति वृक्षः अत्र नास्ति वृक्षः तत्र नास्ति वृक्षः कुत्र अस्ति वृक्षः अन्यत्र अस्ति अन्यत्र वृक्षः कुत्र अस्ति वृक्षः अन्यत्र अस्ति सोमनाथमन्दिरम् अस्ति सोमनाथमन्दिरम् अत्र नास्ति सोमनाथमन्दिरं तत्र नास्ति सोमनाथमन्दिरं कुत्र अस्ति अन्यत्र अस्ति अन्यत्र गंगा नदी अस्ति गंगा नदी कुत्र अस्ति अन्यत्र अस्ति नरेंद्र मोदी जी अस्ति नरेंद्र मोदी जी कुत्र अस्ति अन्यत्र नरेंद्र मोदी जी अन्यत्र अस्ति हिमालयः अस्ति हिमालयः कुत्र अस्ति अन्यत्र अस्ति अन्यत्र उत्तमम् सम्यक् बालकः अस्ति बालकः अन्यत्र अस्ति चषकः अस्ति चषकः अन्यत्र अस्ति पुस्तकम् अस्ति पुस्तकम् अन्यत्र अस्ति घटी अस्ति घटी अन्यत्र अस्ति स्यूतः अस्ति अन्यत्र अस्ति जनकः अस्ति जनकः अन्यत्र अस्ति जननी अस्ति जननी अन्यत्र अस्ति सम्यक् अत्र तत्र अन्यत्र कुत्र ईश्वरः अस्ति ईश्वरः अत्र अस्ति ईश्वरः तत्र अस्ति ईश्वरः अन्यत्र अस्ति ईश्वरः कुत्र अस्ति सर्वत्र ईश्वरः सर्वत्र अस्ति सर्वत्र सर्वत्र देवः अस्ति
देवः देवः अत्र अस्ति अत्र अस्ति देवः देवः तत्र तत्र अस्ति अस्ति देवः देवः अन्यत्र अन्यत्र अस्ति अस्ति देवः देवः कुत्र कुत्र अस्ति देवः अन्यत्र सर्वत्र अस्ति सर्वत्र अस्ति सर्वत्र अस्ति वायुः अस्ति वायुः वायुः सर्वत्र अस्ति प्रकाशः अस्ति प्रकाशः सर्वत्र अस्ति प्रकाशः सर्वत्र अस्ति संस्कृतम् अस्ति संस्कृतं सर्वत्र अस्ति सर्वत्र अस्ति संस्कृतं सर्वत्र अस्ति ईश्वरः सर्वत्र अस्ति देवः सर्वत्र अस्ति सर्वत्र सर्वत्र कृष्णः अस्ति कृष्णः सर्वत्र अस्ति सर्वत्र अस्ति शिवः अस्ति शिवः सर्वत्र सर्वत्र अस्ति जलम् अस्ति जलं सर्वः अस्ति सर्वत्र सम्यक् अत्र अत्र तत्र अन्यत्र अन्यत्र सर्वत्र कुत्र कुत्र सम्यक् इति अत्र अत्र तत्र अन्यत्र अन्यत्र सर्वत्र कुत्र गोविन्दनन्दिनी भगिनी अत्र तत्र अन्यत्र सर्वत्र कुत्र उत्तमम् कपिल महोदय अत्र तत्र सर्वत्र अन्यत्र अन्यत्र सर्वत्र कुत्र उत्तमम् आशीष महोदय ध्वनिः नास्ति अत्र अत्र तत्र अन्यत्र सर्वत्र कुत्र उत्तमं प्रेमानंद महोदय अत्र तत्र अन्यत्र सर्वत्र कुत्र भक्ति भगिनी मैले कहा भैया गगन अस्तु Oh, sorry, you asked for me. Sorry. गगन अत्र अत्र तत्र अन्यत्र सर्वत्र कुत्र अभिनयं करोतु हस्त अभिनयं वदतु अत्र तत्र अन्यत्र सर्वत्र कुत्र उत्तमं सद्य अत्र अत्र तत्र अन्यत्र सर्वत्र कुत्र सर्वत्र सम्यक् सर्वत्र दानिका भगिनी अत्र तत्र अन्यत्र सर्वत्र कुत्र सम्यक् अपूर्वा भगिनी अत्र तत्र अन्यत्र सर्वत्र कुत्र बालकः बालकः अत्र अस्ति बालकः तत्र अस्ति बालकः अन्यत्र अस्ति बालकः कुत्र अस्ति बालकः सर्वत्र अस्ति चषकः अस्ति वदतु चषकः अत्र अस्ति चषकः अत्र अस्ति चषकः अन्यत्र अस्ति चषकः कुत्र अस्ति चषकः सर्वत्र अस्ति ईश्वरः अस्ति
ईश्वर ईश्वरः अत्र अत्र अस्ति अस्ति तत्र सर्वत्र ईश्वरः तत्र अस्ति अन्यत्र अन्यत्र अस्ति अस्ति ईश्वर ईश्वरः कुत्र सर्वत्र अस्ति अस्ति ईश्वर सर्वत्र सर्वत्र सम्यक् देवः अस्ति देवः अस्ति अत्र अस्ति देवः देवः अत्र तत्र अस्ति अस्ति देवः देवः कुत्र अन्यत्र अस्ति अस्ति देवः देवः कुत्र अस्ति सर्वत्र अस्ति देवः सर्वत्र अस्ति सम्यक् उत्तमं पूनं भगिनी बालकः बालकः अत्र अस्ति बालकः तत्र अस्ति बालकः अन्यत्र अस्ति बालकः कुत्र अस्ति बालकः सर्वत्र अस्ति सम्यक् उत्तमम् अपूर्वा भगिनी पुस्तकं पुस्तकम् अत्र अस्ति पुस्तकं तत्र अस्ति पुस्तकम् अन्यत्र अस्ति पुस्तकं कुत्र अस्ति पुस्तकं सर्वत्र अस्ति सम्यक् गगन चषकः चषकः अत्र अस्ति चषकः तत्र अस्ति चषकः अन्यत्र अस्ति चषकः कुत्र अस्ति चषकः सर्वत्र अस्ति लविना भगिनी कूपी उपि कूपी उपि अत्र अस्ति उपि तत्र अस्ति उपि अन्यत्र अस्ति उपि कुत्र अस्ति उपि सर्वत्र अस्ति सम्यक् उत्तमं दत्तात्रेय महोदय संस्कृतं संस्कृतम् अत्र अस्ति संस्कृतं तत्र अस्ति संस्कृतम् अन्यत्र अस्ति संस्कृतं कुत्र अस्ति संस्कृतं सर्वत्र अस्ति उत्तमं रुचिता भगिनी देवः देवः अत्र अस्ति देवः तत्र अस्ति देवः अन्यत्र अस्ति देवः कुत्र अस्ति देवः सर्वत्र अस्ति उत्तमं स्पष्टम् अन्य कोऽपि वदति वा अत्र तत्र अन्यत्र कुत्र सर्वत्र आनमन् वदतु एकं पदं स्वीकरोतु वदतु चषकः बालकः पुत्रः पुस्तकं घटी कंसः चमसः लेखनी अङ्कनी वदतु लक्ष्मी देवी अत्र अस्ति लक्ष्मी देवी तत्र अस्ति लक्ष्मी देवी कुत्र अस्ति लक्ष्मी देवी अन्यत्र अस्ति लक्ष्मी देवी सर्वत्र अस्ति अस्तु धन्यवादाः अन्य कोऽपि वदति वा अत्र तत्र अन्यत्र कुत्र सर्वत्र शर्मिला भगिनी वदतु जनकः अत्र अस्ति जनकः तत्र अस्ति जनकः अन्यत्र अस्ति जनकः सर्वत्र अस्ति जनकः कुत्र अस्ति उत्तम सम्यक् धृति दूरवाणी अत्र अस्ति दूरवाणी तत्र अस्ति दूरवाणी अन्यत्र अस्ति दूरवाणी कुत्र अस्ति दूरवाणी सर्वत्र अस्ति सम्यक् गोपीनाथ भट्ट महोदय हाँ गोविन्दनन्दिनी वदतु गति अत्र अस्ति गति तत्र अस्ति गति अन्यत्र अस्ति गति कुत्र अस्ति गति सर्वत्र अस्ति उत्तमम् दत्तात्रेय महोदय वदति वा वदतु ध्वनिः नास्ति कृपया अन्म्यूट् करोतु वैद्य अत्र अस्ति वैद्य तत्र अस्ति वैद्य अन्यत्र अस्ति वैद्य कुत्र अस्ति वैद्य सर्वत्र अस्ति सम्यक् अश्विनी भगिनी राजीव महोदय शंसीराज भगिनी प्रयत्नं कर्तुम् इच्छति वा राजीव महोदय वदतु शिलाखंड अत्र अस्ति शिलाखंड तत्र अस्ति
शिलाखंड अन्यत्र अस्ति। शिलाखण्डः कुत्र अस्ति? शिलाखण्डः सर्वत्र अस्ति। सर्वत्र अस्ति। सम्यक्। संसीराज। छात्रा अत्र अस्ति, अध्यापिका तत्र अस्ति, एवं नास्ति। छात्रः अत्र अस्ति, छात्रः तत्र अस्ति। तत्र एकम्। अस्ति। ओके। छात्रा कुत्र अस्ति? छात्रः सर्वत्र अस्ति, छात्रः अन्यत्र अस्ति। वदतु। अत्र, अत्र, तत्र, तत्र, अन्यत्र, अन्यत्र, कुत्र? कुत्र, सर्वत्र। सर्वत्र। छात्रः अत्र अस्ति, छात्रा अत्र अस्ति, छात्रः तत्र अस्ति, छात्रा तत्र अस्ति, छात्रः अन्यत्र अस्ति, छात्रा अन्यत्र अस्ति, छात्रः कुत्र अस्ति? छात्रा कुत्र अस्ति? छात्रः सर्वत्र अस्ति। छात्रा सर्वत्र अस्ति। सम्यक्। उमा, वदतु। बालकः, बालक अत्र अस्ति, बालक तत्र अस्ति, बालक अन्यत्र अस्ति, बालक कुत्र अस्ति, बालक सर्वत्र अस्ति। उत्तमं। सम्यक्। भगवान अस्तु, स्पष्टम्। अत्र, तत्र, अन्यत्र, कुत्र? सर्वत्र। अस्तु। अग्रे। दूरवाणी, दूरवाणी, मम दूरवाणी, मम दूरवाणी, मम दूरवाणी। उपनेत्रम्, मम उपनेत्रम्, मम उपनेत्रम्, उपनेत्रम्, पुस्तकम्, पुस्तकम्, मम पुस्तकम्। सम्यक्। उत्तमम्। स्थालिका, स्थालिका, मम स्थालिका। मम स्थालिका, चषकः, मम चषकः। कूपी, कूपी, मम कूपी। सम्यक्। उत्तमं। मम, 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 मम नाम वन्दना। मम नाम, मम नाम, मम नाम वन्दना। नामः न, नाम। मम नाम, मम नाम वन्दना। कपिलः, नमनः। उत्तमं। पुस्तकम्, मम पुस्तकम्, मम पुस्तकम्, उपनेत्रम्, मम उपनेत्रम्, दूरवाणी, मम दूरवाणी, गृहम्, गृहम्, कूपी, कूपी, कार्यानम्, मम कार्यानम्, फलम्, मम फलम्, सङ्गणकम्, मम सङ्गणकम्, दूरदर्शनम्, मम दूरदर्शनम्, पुस्तकम्, मम पुस्तकम्, जनकः, जनकः, जननी, जननी, पुत्रः, मम पुत्रः, पुत्री, मम पुत्री, पितामहः, मम पितामहः, पितामही, पितामही। सम्यक्। उत्तमं। मम, मम वाक्यं मम, मम लेखनी, सम्यक्। आशीष महोदय। मम, मम नाम आशीष।
सम्यक्। मम लेखनी, मम अङ्कनी। सम्यक्। गगन, मम मम पुस्तकं। पूनम भगिनी, मम मम गृहम्। मम गृहं। दानिका भगिनी, मम मम उपि। मम कूपी। सम्यक्। स्पष्टं किल? मम मम। सम्यक्। एकनिमिषम्। चिन्ता नास्ति। दत्तात्रेय महोदय, मम उपनेत्रम् अत्र अस्ति। एकनिमिषम्। मम उपनेत्रम् अत्र अस्ति। एकनिमिषम्। मम उपनेत्रम् अत्र अस्ति, भवतः उपनेत्रं तत्र अस्ति। भवतः। मम उपनेत्रम् अत्र अस्ति, भवतः उपनेत्रं तत्र अस्ति। भवतः। सम्यक्। पुस्तकं कोऽपि अस्ति वा? गगन, पुस्तकम् अस्ति वा? पुस्तकम् अस्ति वा? पुस्तकम् मम पुस्तकम् अत्र अस्ति, भवतः पुस्तकं तत्र अस्ति। मम भवतः। सम्यक्। उत्तमं। मम भवतः। मम भवतः। आशीष महोदय, कूपी अस्ति वा? कूपी। दूरवाणी अस्ति। मम दूरवाणी अत्र अस्ति, भवतः दूरवाणी तत्र अस्ति। मम दूरवाणी अत्र अस्ति, भवतः दूरवाणी तत्र अस्ति। मम पुस्तकम् अत्र अस्ति, भवतः पुस्तकं कुत्र अस्ति? तत्र अस्ति। पुस्तकं तत्र अस्ति। अत्र अस्ति। पुस्तकं तत्र भवतः पुस्तकं तत्र अस्ति। मम पुस्तकम् अत्र अस्ति। भवतः पुस्तकं कुत्र अस्ति? भवतः सम्यक्। मम पुस्तकम् अत्र अस्ति। उत्तमं। सम्यक्। दत्तात्रेय महोदय, मम उपनेत्रम् अत्र अस्ति, भवतः उपनेत्रं कुत्र अस्ति? भवतः उपनेत्रं तत्र अस्ति। कृपया दत्तात्रेय महोदय वदतु। वदतु। मम उपनेत्रम् अत्र अस्ति। सम्यक्। उत्तमं। मम उपनेत्रम् अत्र अस्ति। भवतः। मम भवतः। कपिल महोदय, वीडियो ऑन करोति वा? महोदय, भवतः मीन्स एकनिमिषं भगिनि, एकनिमिषम्। मम घटी अत्र अस्ति। कपिल महोदय, भवतः घटी तत्र अस्ति। मम घटी अत्र अस्ति, भवतः घटी कुत्र अस्ति? मम घटी अत्र अस्ति। सम्यक्। उत्तमं। भवतः। भवतः। मम भवतः। रमेशः, सुरेशः, गणेशः, आशिषः, कपिलः, दत्तात्रेयः, गगनः भवतः। मम भवतः। इदानीम् एकनिमिषम्।
भक्ति भगिनी। मम उपनेत्रम् अत्र अस्ति। भक्ति भगिनी, भवत्याः उपनेत्रं तत्र अस्ति। भवत्याः भवत्याः उपनेत्रं तत्र अस्ति। मम उपनेत्रम् अत्र अस्ति। भवत्याः उपनेत्रं कुत्र अस्ति? मम उपनेत्रं यत्र अस्ति। अत्र अस्ति। सम्यक्। मम कपाटिका तत्र अस्ति। भवत्याः कपाटिका कुत्र अस्ति? मम कपाटिका अत्र अस्ति। उत्तमं, सम्यक्। भवत्याः, मम, भवत्याः। सम्यक्। अपूर्वा भगिनी किमस्ति दर्शयतु। लेखनी। सम्यक्, धन्यवादाः। लेखनी। मम लेखनी अत्र अस्ति। भवत्याः लेखनी कुत्र अस्ति? मम लेखनी अत्र अस्ति। सम्यक्। भवत्याः। मम भवत्याः। पुत्रः अन्यत्र अस्ति। भवत्याः पुत्रः कुत्र अस्ति? मम पुत्र नास्ति। चिन्ता नास्ति, वाक्यं वदतु। पुत्री अस्ति, चिन्ता नास्ति। मम पुत्र अत्र अस्ति। मम पुस्तकम् अस्ति। मम पुस्तकम् अन्यत्र अस्ति। भवत्याः पुस्तकं कुत्र अस्ति? मम पुस्तकम् अत्र अस्ति। सम्यक्, स्पष्टं। भवतः, भवत्याः। उमा अस्तु। दानिका भगिनी किमस्ति? लेखनी, अङ्कनी, कूपी अस्ति वा? दूरवाणी, घटी किमस्ति? पत्रमस्ति। सम्यक्। मम पत्रम् अत्र अस्ति। भवत्याः पत्रं कुत्र अस्ति? मम पत्रम् अत्र अस्ति। भवत्याः। स्पष्टं। मम, भवत्याः। सम्यक्, उत्तमम्। मम, भवतः, भवतः, भवत्याः, मम, भवतः, भवत्याः। जनकः, मम जनकः, भवतः जनकः, भवत्याः जनकः, जननी, मम जननी, भवतः जननी, जननी। पुस्तकं, मम पुस्तकं, भवतः पुस्तकं। मम गृहं, भवतः गृहं, भवत्याः गृहं। सम्यक्, उत्तमम्। पुनः भगिनी। लेखनी, मम लेखनी, भवतः लेखनी, भवत्याः लेखनी। सम्यक्, उत्तमं। भक्ति भगिनी। अङ्कनी, मम अङ्कनी, भवत्या अङ्कनी, भवत्याः अङ्कनी। मम, भवतः, भवत्याः, पुनः मम, भवत्याः। कूपी, मम कूपी, भवतः कूपी, भवत्याः कूपी। भवत्याः कूपी। सम्यक्। लविना भगिनी। दूरवाणी, मम दूरवाणी, भवत्याः दूरवाणी, भवत्याः दूरवाणी। मम, भवतः, भवत्याः, मम, भवतः, भवत्याः। सम्यक्, उत्तमम्।
दत्तात्रेय महोदय, मम उपनेत्रम् अत्र अस्ति, भवतः उपनेत्रं कुत्र अस्ति? मम उपनेत्रम् अत्र अस्ति। मम नाम वन्दना, भवतः नाम किम्? मम नाम दत्तात्रेय। उत्तमम्। आशीष महोदय, मम दूरवाणी अत्र अस्ति, भवतः दूरवाणी कुत्र अस्ति? मम दूरवाणी अत्र अस्ति। मम नाम वन्दना, भवतः नाम किम्? मम नाम आशीष। मम नाम आशिषः। सम्यक्। गगन्, मम पुस्तकम् अत्र अस्ति, भवतः पुस्तकं कुत्र अस्ति? मम पुस्तकम् अत्र अस्ति। मम नाम वन्दना, भवतः नाम किम्? मम नाम गगनः। सम्यक्, उत्तमम्। गगन्, अत्र प्रेमानन्द महोदयः अस्ति। पृच्छतु, पुस्तकं, दूरवाणी, उपनेत्रं। मम नाम गगनः, भवतः नाम किम्? मम नाम प्रेमानंद, भवतः सम्यक्। नाम ओके, भवतः नाम प्रेमानन्द गगनः। महोदय, एकनिमिषं। प्रेमानन्द महोदय, अत्र दत्तात्रेय महोदय अस्ति, पृच्छतु। भवतः नाम किम्? भवतः नाम किम्? मम नाम दत्तात्रेय। सम्यक्। भवतः दत्तात्रेय नाम महोदय, किम्? अत्र आशीष महोदयः अस्ति, प्रश्नं पृच्छतु। मम नाम दत्तात्रेय, भवतः नाम किम्? मम नाम आशीष। सम्यक्। आशीष महोदय, अत्र नमन् अस्ति, प्रश्नं पृच्छतु। मम नाम कुत्र अस्ति? मम नाम आशीषः, भवतः नाम कुत्र अस्ति? किम्? किम् अस्ति? भवतः नाम किम्? मम नाम नमनः, भवतः कार्य किम्? नमन्, एकनिमिषम्। अत्र कपिल महोदय अस्ति, पृच्छतु। मम नाम नमनः, भवतः नाम किम्? मम नाम कपिलः। सम्यक्। राजीव महोदय अस्ति वा? राजीव मम महोदय, नाम कपिल महोदय, कपिल महोदय, मम अत्र नाम राजीव कपिलः, महोदयः अस्ति। भवतः नाम किम्? मम नाम राजीव। सम्यक्। सन्देश महोदय अस्ति वा? अन्य कोऽपि महोदयः अस्ति वा? मम नाम गोपीनाथः। भवतः नाम किम्? सम्यक्, उत्तमं गोपीनाथ महोदय, धन्यवादः। मम नाम सांसी, भवत्याः नाम किम्? एकनिमिषम्। महोदयः अस्तु, भवतः अस्तु। इदानीं भक्ति भगिनी, मम उपनेत्रम् अत्र अस्ति, भवत्याः उपनेत्रं कुत्र अस्ति? मम उपनेत्रम् अत्र अस्ति। मम नाम वन्दना, भवत्याः नाम किम्? मम नाम भक्ति। उत्तमं। रुचिता भगिनी, किमस्ति? पुस्तकं, लेखनी, अङ्कनी किमपि अस्ति वा? स्यूतः, उत्तमं। मम स्यूतः अत्र अस्ति, भवत्याः स्यूतः कुत्र अस्ति? मम स्यूत अत्र अस्ति। मम नाम वन्दना, भवत्याः नाम किम्? मम नाम रुचिता अस्ति। सम्यक्, मम नाम रुचिता। भवत्याः, लविना भगिनी, मम दूरवाणी अन्यत्र अस्ति, भवत्याः दूरवाणी कुत्र अस्ति? मम नाम लावण्या अस्ति। एकनिमिषम्। भवत्याः नाम किम्? मम दूरवाणी अन्यत्र अस्ति। मम दूरवाणी अन्यत्र अस्ति। भवत्याः दूरवाणी कुत्र अस्ति? भवत्याः दूरवाणी कुत्र अस्ति? उत्तरं वदतु। भवत्याः दूरवाणी कुत्र अस्ति? भवत्याः दूरवाणी अन्यत्र अस्ति। मम दूरवाणी अन्यत्र। मम दूरवाणी अन्यत्र अस्ति। सम्यक्। मम नाम वन्दना, भवत्याः नाम किम्?
मम नाम लावण्या। लावण्या भवत्याः नाम किम्? उत्तमं भगिनी, धन्यवादाः। संसीराज भगिनी, मम पुस्तकम् अन्यत्र अस्ति, भवत्याः पुस्तकं कुत्र अस्ति? मम पुस्तकम् अत्र अस्ति। मम नाम वन्दना, भवत्याः नाम किम्? मम नाम सांसी, भवत्याः नाम किम्? मम नाम वन्दना, धन्यवादः। सांसी भगिनी, अत्र धृति अस्ति, पृच्छतु। भवत्या। मम नाम सांसी, भवत्याः नाम किम्? धृति वदतु। भवत्याः नाम किम्? भवत्याः नाम किम्? धृति वदतु। मम मम नाम धृति। अत्र उमा अस्ति, पृच्छतु। धृति उमा अस्ति, पृच्छतु भवत्याः नाम किम्? भवत्याः नाम किम्? उमा। मम नाम उमा। सम्यक्। स्वाति भगिनी अस्ति, उमा स्वाति भगिनी अस्ति, पृच्छतु। भवत्याः नाम किम्? भवत्याः नाम किमस्ति? भवत्याः नाम किम्? स्वाति भगिनी। मम नाम स्वाति। स्वाति भगिनी, अत्र अपूर्वा भगिनी अस्ति, पृच्छतु। मम नाम स्वाति, भवत्या नाम किम्? मम नाम अपूर्वा। अपूर्वा भगिनी, अत्र निर्मला भगिनी अस्ति, पृच्छतु। निर्मला भगिनी, मम नाम अपूर्वा, भवत्याः नाम किम्? अन्म्यूट्। न भवति वा? अस्तु, चिन्ता नास्ति। पूनम भगिनी अस्ति, अपूर्वा भगिनी, पूनम भगिनी अस्ति। पूनम भगिनी, मम नाम अपूर्वा, भवत्याः नाम किम्? मम नाम पूनम अस्ति। सम्यक्। पूनम भगिनी, अत्र एका बालिका अस्ति, पृच्छतु भवत्याः नाम किम्? मम नाम पूनम, बालिकाः नाम किम्? भवत्याः नाम किम्? भवत्याः नाम किम्? वदतु बालिका, भवत्याः नाम किम्? शीघ्रं शीघ्रं वदतु। वदति वा? अस्तु, चिन्ता नास्ति। स्पष्टं वा? भवतः, भवत्याः, मम, भवतः, भवत्याः। सम्यक्। शर्मिला भगिनी, दत्तात्रेय महोदय, परस्परं भाषणं करोति वा? मम पुस्तकम् अत्र अस्ति, भवतः पुस्तकं कुत्र अस्ति? मम उपनेत्रम् अत्र अस्ति, भवतः उपनेत्रं कुत्र अस्ति? मम नाम, भवतः नाम, वदतु। मम उपनेत्रम् अत्र अस्ति, भवतः उपनेत्रं कुत्र अस्ति? मम उपनेत्रम् अत्र अस्ति, भवत्याः उपनेत्रं कुत्र अस्ति? मम उपनेत्रम् अत्र अस्ति, मम नाम शर्मिला, भवतः नाम किम्? मम नाम दत्तात्रेय, भवत्याः नाम किम्? मम नाम शर्मिला। धन्यवादः। सम्यक्, उत्तमं, धन्यवादः। अन्य कः प्रयत्नं कर्तुम् इच्छति? आशीष महोदयः, अन्य स्वाति भगिनी प्रयत्नं करोति वा? परस्परं भाषणं। मम नाम आशीष, भगत्य नाम किम्? मम नाम स्वाति, भवतः नाम किम्? भवतः नाम किम्? भवतः पुस्तकं कुत्र अस्ति? दूरवाणी कुत्र अस्ति? एवं परस्परं भाषणं। मम दूरवाणी अत्र अस्ति, भगत्य दूरवाणी कुत्र अस्ति? उत्तमं। मम दूरवाणी अन्यत्र अस्ति। उत्तमं, सम्यक्। भवत्याः, मम, भवतः, भवत्याः। स्पष्टं? संशयः अस्ति वा? नास्ति वा? मम, आङ्ग्लं किम्?
भवतः आङ्ग्लं किम् आवश्यकं वा आङ्ग्लं न आवश्यकम् अनुवादः न आवश्यकः किल अवगच्छति किल सम्यक् अवगच्छति मम भवतः भवत्याः अवगच्छति अवगच्छति भवतः भवत्याः स्पष्टं नास्ति भवतः मम स्पष्टमस्ति मम उपनेत्रं भक्ति भगिनी भवत्याः उपनेत्रं दत्तात्रेय महोदय भवतः उपनेत्रम् तो भवतः भवत्याः स्पष्टं भवतः भवत्याः दत्तात्रेय महोदयः भवतः आशीष महोदयः भवतः नमन बालकः भवतः गगन बालकः भवतः धृति बालिका भवत्याः सद्या बालिका भवत्याः भक्ति भगिनी भवत्याः शर्मिला भगिनी भवत्याः जेंडर जेंडर धन्यवादः शान्तिमन्त्रं वदामः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति धन्यवाद भगिनी हरे कृष्ण कृष्ण हरे कृष्ण